भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्यां पञ्चत्रिंशः पाठः। पञ्चत्रिंशः अकारान्तः पुल्लिङ्गः पञ्चत्रिंशः शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनं। पञ्चत्रिंशः विशेषणं पाठः विशेष्यः। पञ्चत्रिंशच्च पञ्चत्रिंशत् पञ्चत्रिंशतां पूरणः पञ्चत्रिंशः। 35वां पाठ। वानरयूथं वानरयूथम् अकारान्तः नपुंसकलिङ्ग वानरयूथ शब्दः प्रथमा विभक्तिः एकवचनं। वानरस्य यूथं वानरयूथं बंदरों का समूह। वानरो वृक्षे वसति वानरः अकारान्तः पुल्लिङ्गः वानर शब्दः प्रथमा विभक्तिः एकवचनं। वृक्षे अकारान्तः पुल्लिङ्गः वृक्ष शब्दः सप्तमी विभक्तिः एकवचनं। वसति वसनिवास्य धातुः लट् लकार प्रथमपुरुषः एकवचनं। बंदर वृक्ष पर रहता है। बहूनां वानराणां समूहः प्रायः इतस्ततः चरन् दृश्यते। बहूनां सर्वनाम पुल्लिङ्ग बहु शब्दः षष्ठी विभक्तिः बहुवचनं। वानराणाम् अकारान्तः पुल्लिङ्गः वानर शब्दः षष्ठी विभक्तिः बहुवचनं। समूहः अकारान्तः पुल्लिङ्गः समूह शब्दः प्रथमा विभक्तिः एकवचनं। प्रायः अव्ययः इतस्ततः अव्ययः। चरन् तकारान्तः पुल्लिङ्गः चरत् शब्दः प्रथमा विभक्तिः एकवचनं। दृश्यते दृशिर्प्रेक्षणे धातुः लट् लकार प्रथमपुरुषः एकवचनं। बहूनां विशेषणं वानराणां विशेष्यः। बहुत सारे बंदरों का झुंड प्रायः इधर उधर घूमता हुआ दिखता है। स वानरयूथम इति कथ्यते। सह सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं। वानरयूथम अकारान्तः नपुंसकलिंग वानरयूथ शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः कथ्यते। कथ वाक्यप्रबन्धे धातुः लट् लकार प्रथमपुरुषः एकवचनं। वह बंदरों का झुंड ऐसा कहा जाता है। वानराः वृक्षात् वृक्षं प्लवन्ते। वानराः अकारान्तः पुल्लिङ्गः वानर शब्दः प्रथमा विभक्तिः बहुवचनं। वृक्षात् अकारान्तः पुल्लिङ्गः वृक्ष शब्दः पंचमी विभक्तिः एकवचनं। वृक्षम् अकारान्तः पुल्लिङ्गः वृक्ष शब्दः द्वितीया विभक्तिः एकवचनं। प्लवन्ते प्लुङ्गतौ धातुः लट् लकार प्रथमपुरुषः बहुवचनं। बंदर वृक्ष से वृक्ष पर कूदते हैं। अतिचपलास्ते स्वभावतो वर्तन्ते। अतिचपलाः अकारान्तः पुल्लिङ्गः अतिचपल शब्दः प्रथमा विभक्तिः बहुवचनं। ते सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः बहुवचनं। स्वभावतः अव्ययः वर्तन्ते वृतुवर्तने धातुः लट् लकार प्रथमपुरुषः बहुवचनं। ते विशेषणम् अतिचपलाः विशेष्यः। वे स्वभाव से बहुत चपल होते हैं। फलैः कंदैश्च उदरभरणं कुर्वन्ति। फलैः अकारान्तः नपुंसकलिङ्ग फलशब्दः तृतीया विभक्तिः बहुवचनं। कंदैः अकारान्तः पुल्लिङ्गः कंदशब्दः तृतीया विभक्तिः बहुवचनं च अव्ययः। उदरभरणम् अकारान्तः नपुंसकलिङ्ग उदरभरण शब्दः द्वितीया विभक्तिः एकवचनं। कुर्वन्ति डुक्रियकरणे धातुः लट् लकार प्रथमपुरुषः बहुवचनं। उदरस्य भरणम् उदरभरणं तत् उदरभरणम्। फल और कंदों से पेट भरते हैं। वानरान् आगतान् दृष्ट्वा बालकाः सानन्दं क्षिपन्ति तेषु उपलान्। वानरान् अकारान्तः पुल्लिङ्गः वानर शब्दः द्वितीया विभक्तिः बहुवचनं। आगतान् अकारान्तः पुल्लिङ्गः आगत शब्दः द्वितीया विभक्तिः बहुवचनं। दृष्ट्वा अव्ययः। बालकाः अकारान्तः पुल्लिङ्गः बालक शब्दः प्रथमा विभक्तिः बहुवचनं। सानन्दम् अव्ययः। क्षिपन्ति क्षिपप्रेरणे धातुः लट् लकार प्रथमपुरुषः बहुवचनं। तेषु सर्वनाम पुल्लिङ्ग तत् शब्दः सप्तमी विभक्तिः बहुवचनं। उपलान् अकारान्तः पुल्लिङ्गः उपल शब्दः द्वितीया विभक्तिः बहुवचनम्। आगतान् विशेषणं वानरान् विशेष्यः। आनंदेन सह सानंदम। बच्चे
आए हुए बंदरों को देखकर आनंद के साथ उन पर पत्थर फेंकते हैं। प्लवनैश्चीत्कारेश्च विडम्बयन्ति तान्। प्लवनैः अकारान्तः नपुंसकलिङ्गः प्लवनशब्दः तृतीया विभक्तिः बहुवचनं। चीत्कारैः अकारान्तः पुल्लिङ्गः चीत्कारशब्दः तृतीया विभक्तिः बहुवचनं। च अव्ययः विडम्बयन्ति। विडम्बि धातुः लट् लकार प्रथमपुरुषः बहुवचनं। तान् सर्वनाम पुल्लिंग तत्शब्दः द्वितीया विभक्तिः बहुवचनम्। उनको कूदने के द्वारा और चीत्कारों के द्वारा उकसाते हैं। तेभ्यः खाद्यमपि प्रयच्छन्ति। तेभ्यः सर्वनाम पुल्लिंग तत्शब्दः चतुर्थी विभक्तिः बहुवचनं। खाद्यम् अकारान्तः नपुंसकलिंग खाद्यशब्दः द्वितीया विभक्तिः एकवचनम् अपि अव्ययः। प्रयच्छन्ति प्रपूर्वक दान दाने धातुः लट् लकार प्रथम पुरुषः बहुवचनम्। उनको खाने के पदार्थ भी देते हैं। प्रकृत्या वानराः अनुकरणशीलाः। प्रकृत्या इकारान्तः स्त्रीलिङ्गः प्रकृतिशब्दः तृतीया विभक्तिः एकवचनं। वानराः अकारान्तः पुल्लिङ्गः वानरशब्दः प्रथमा विभक्तिः बहुवचनम्। अनुकरणशीलाः अकारान्तः पुल्लिङ्गः अनुकरणशीलशब्दः प्रथमा विभक्तिः बहुवचनम्। अनुकरणशीलाः विशेषणं वानराः विशेष्यः। अनुकरणं शीलं यस्य सः अनुकरणशीलः ते अनुकरणशीलाः। बंदर स्वभाव से अनुकरणशील होते हैं। यद्यदन्यैः क्रियते तत्तदेव अनुकर्तुं ते बहुशः प्रयतन्ते। यत् सर्वनाम नपुंसकलिंग यत् शब्दः प्रथमा विभक्तिः एकवचनम्। अन्यैः सर्वनाम पुल्लिंग अन्यत् शब्दः तृतीया विभक्तिः बहुवचनं। क्रियते डुक्रियकरणे धातुः लट् लकार प्रथम पुरुषः एकवचनं। तत् सर्वनाम नपुंसकलिंग तत् शब्दः द्वितीया विभक्तिः एकवचनम् एव अव्ययः। अनुकर्तुम् अव्ययः। ते सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः बहुवचनं। बहुशः अव्ययः। प्रयतन्ते प्रपूर्वक यति प्रयत्ने धातुः लट् लकार प्रथम पुरुषः बहुवचनम्। जो दूसरों के द्वारा किया जाता है उसको अनुकरण करने के लिए वे बहुत प्रकार से प्रयत्न करते हैं। अथ एकदा कश्चित् पथिकः किमपि नगरं प्रस्थितः। अथ अव्ययः एकदा अव्ययः कश्चित् अव्ययः पथिकः अकारान्तः पुल्लिङ्गः पथिकशब्दः प्रथमा विभक्तिः एकवचनं। किं सर्वनाम नपुंसकलिंग किं शब्दः द्वितीया विभक्तिः एकवचनम् अपि अव्ययः। नगरम् अकारान्तः नपुंसकलिंग नगरशब्दः द्वितीया विभक्तिः एकवचनं। प्रस्थितः अकारान्तः पुल्लिङ्गः प्रस्थितशब्दः प्रथमा विभक्तिः एकवचनम्। कश्चित् विशेषणं पथिकः विशेष्यः। प्रस्थितः विशेषणं। किं विशेषणं नगरं विशेष्यः। एक बार कोई पथिक किसी नगर को प्रस्थान किया। तस्य मस्तके शिरस्कानां महान् भार आसीत्। तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं। मस्तके अकारान्तः नपुंसकलिंग मस्तकशब्दः सप्तमी विभक्तिः एकवचनं। शिरस्कानां अकारान्तः नपुंसकलिंग शिरस्कशब्दः षष्ठी विभक्तिः बहुवचनं। महान् तकारान्तः पुल्लिंगः महत् शब्दः प्रथमा विभक्तिः एकवचनं। भारः अकारान्तः पुल्लिंगः भारशब्दः प्रथमा विभक्तिः एकवचनम्। आसीत् असभुवि धातुः लङ् लकार प्रथम पुरुषः एकवचनम्। महान विशेषणं भारः विशेष्यः। उसके मस्तक पर टोपियों का बहुत बड़ा भार था। मार्गेण गच्छता तेन प्राप्ता कापि वृक्षवाटिका। मार्गेण अकारान्तः पुल्लिङ्गः मार्गशब्दः तृतीया विभक्तिः एकवचनं। गच्छता
तकारान्तः पुल्लिङ्गः गच्छत् शब्दः तृतीया विभक्तिः एकवचनं, तेन सर्वनामपुल्लिङ्ग तत् शब्दः तृतीया विभक्तिः एकवचनं। प्राप्ता आकारान्तः स्त्रीलिङ्गः प्राप्ता शब्दः प्रथमा विभक्तिः एकवचनं। का सर्वनाम स्त्रीलिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः वृक्षवाटिका आकारान्तः स्त्रीलिङ्गः वृक्षवाटिका शब्दः प्रथमा विभक्तिः एकवचनम्। वृक्षाणां वाटिका वृक्षवाटिका, मार्ग से जाते हुए उसके द्वारा कोई वृक्ष वाटिका प्राप्त की गई। तच्छीतलं स्थलं दृष्ट्वा प्रवासेन श्रान्तः सः पान्थः अचिन्तयत्। तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं। शीतलम् अकारान्तः नपुंसकलिङ्ग शीतल शब्दः द्वितीया विभक्तिः एकवचनं। स्थलम् अकारान्तः नपुंसकलिङ्ग स्थल शब्दः द्वितीया विभक्तिः एकवचनं। दृष्ट्वा अव्ययः प्रवासेन अकारान्तः पुल्लिङ्गः प्रवास शब्दः तृतीया विभक्तिः एकवचनं। श्रान्तः अकारान्तः पुल्लिङ्गः श्रान्त शब्दः प्रथमा विभक्तिः एकवचनं। सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। पान्थः अकारान्तः पुल्लिङ्गः पान्थ शब्दः प्रथमा विभक्तिः एकवचनं। अचिन्तयत् चिति संज्ञाने धातुः लङ्लकार प्रथमपुरुषः एकवचनं। तत् शीतलं विशेषणे स्थलं विशेष्यः। श्रान्तः सः विशेषणे पान्थः विशेष्यः। पंथानं नित्यं गच्छति इति पान्थः। उस शीतल स्थल को देखकर यात्रा से थका हुआ वह पथिक सोचा, अहो सुखकरं रमणीयं च एतद् उपवनम्। अहो अव्ययः सुखकरम् अकारान्तः नपुंसकलिङ्ग सुखकर शब्दः प्रथमा विभक्तिः एकवचनं। रमणीयम् अकारान्तः नपुंसकलिङ्ग रमणीय शब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः एतत् सर्वनाम नपुंसकलिङ्ग एतत् शब्दः प्रथमा विभक्तिः एकवचनम्। उपवनम् अकारान्तः नपुंसकलिङ्ग उपवन शब्दः प्रथमा विभक्तिः एकवचनम्। सुखकरं रमणीयम् एतत् विशेषणे विशेषणानि उपवनं विशेष्यः। सुखं करोति इति सुखकरम्। रन्तुं योग्यं रमणीयम्। ओहो यह उपवन सुखकर और सुंदर है। अत्रैव वृक्षतले कञ्चित् कालं विश्रम्य अनन्तरम् अपराह्ने गमिष्यामि समीपस्थां पुरीम् इति। अत्र अव्ययः एव अव्ययः वृक्षतले अकारान्तः नपुंसकलिङ्ग वृक्षतल शब्दः सप्तमी विभक्तिः एकवचनं। कञ्चित् अव्ययः कालम् अकारान्तः पुल्लिङ्गः कालशब्दः द्वितीया विभक्तिः एकवचनं। विश्रम्य अव्ययः अनन्तरम् अकारान्तः नपुंसकलिङ्ग अनन्तरशब्दः प्रथमा विभक्तिः एकवचनं। अपराह्ने अकारान्तः पुल्लिङ्गः अपराह्न शब्दः सप्तमी विभक्तिः एकवचनं। गमिष्यामि गम्लरि गतौ धातुः लृट् लकार उत्तमपुरुषः एकवचनं। समीपस्थाम् आकारान्तः स्त्रीलिङ्गः समीपस्था शब्दः द्वितीया विभक्तिः एकवचनं। पुरीम् ईकारान्तः स्त्रीलिङ्गः पुरी शब्दः द्वितीया विभक्तिः एकवचनम् इति अव्ययः। समीपस्थां विशेषणं पुरीं विशेष्यः। वृक्षस्य तलं वृक्षतलं तस्मिन् वृक्षतले न विद्यते अन्तरं यस्य तत् अनन्तरम्। अह्नः अपरम् अपराह्नः तस्मिन् अपराह्ने। समीपे तिष्ठति इति समीपस्था तां समीपस्थाम्। यहीं पर वृक्ष के नीचे कुछ समय विश्राम करके बाद में मध्याह्न पास में स्थित नगरी को जाऊंगा। ततः कस्यापि तरोर्मूले शिरोभारम् अवस्थाप्य सः सुखं संविष्टः। ततः अव्ययः कस्य सर्वनाम पुल्लिङ्ग किं शब्दः षष्ठी विभक्तिः एकवचनम्। अपि अव्ययः तरोः उकारान्तः पुल्लिङ्गः तरुशब्दः षष्ठी विभक्तिः एकवचनं। मूले अकारान्तः नपुंसकलिङ्ग मूलशब्दः सप्तमी विभक्तिः एकवचनं। शिरोभारम् अकारान्तः पुल्लिङ्गः शिरोभार शब्दः द्वितीया विभक्तिः एकवचनम्। अवस्थाप्य अव्ययः सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। सुखम् अकारान्तः नपुंसकलिङ्ग सुख शब्दः प्रथमा विभक्तिः एकवचनं। संविष्टः अकारान्तः पुल्लिङ्गः संविष्ट शब्दः प्रथमा विभक्तिः
एकवचनं। कस्य विशेषणं तरोः विशेष्यः। शिरसः भारः शिरोभारः तं शिरोभारम। उसके बाद किसी वृक्ष के मूल में सिर के भार को रखकर वह सुखपूर्वक विश्राम किया। तत्र विहरदासीत् किमपि कपियूथम तत्र अव्ययः विहरत्। तकारान्तः नपुंसकलिंग विहरत् शब्दः प्रथमा विभक्तिः एकवचनम्। आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनं। किं सर्वनाम नपुंसकलिंग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः कपियूथम अकारान्तः नपुंसकलिंग कपियूथ शब्दः प्रथमा विभक्तिः एकवचनम्। विहरत् विशेषणं कपियूथम विशेष्यः। किम विशेषणम। वहाँ कोई बंदरों का झुंड घूम रहा था। वृक्षात् वृक्षं प्लवमानाः कपयः तमेव द्रुमम् आगताः यत्र प्रसुप्तः सः प्रवासी। वृक्षात् अकारान्तः पुल्लिङ्गः वृक्षशब्दः पंचमी विभक्तिः एकवचनं। वृक्षम् अकारान्तः पुल्लिङ्गः वृक्षशब्दः द्वितीया विभक्तिः एकवचनं। प्लवमानाः अकारान्तः पुल्लिङ्गः प्लवमानशब्दः प्रथमा विभक्तिः बहुवचनं। कपयः इकारान्तः पुल्लिङ्गः कपिशब्दः प्रथमा विभक्तिः बहुवचनं। तं सर्वनाम पुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनम्। एव अव्ययः द्रुमम् अकारान्तः पुल्लिङ्गः द्रुमशब्दः द्वितीया विभक्तिः एकवचनम्। आगताः अकारान्तः पुल्लिङ्गः आगतशब्दः प्रथमा विभक्तिः बहुवचनं। यत्र अव्ययः प्रसुप्तः अकारान्तः पुल्लिङ्गः प्रसुप्तशब्दः प्रथमा विभक्तिः एकवचनं। सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं। प्रवासी नकारान्तः पुल्लिङ्गः प्रवासिन् शब्दः प्रथमा विभक्तिः एकवचनं। प्लवमानाः विशेषणं कपयः विशेष्यः। तं विशेषणं द्रुमं विशेष्यः। प्रसुप्तः सः विशेषणे प्रवासी विशेष्यः। वृक्ष से वृक्ष पर कूदते हुए बंदर उसी वृक्ष पर आए जहां वह यात्री सो रहा था। वृक्षाद् वृक्षं प्लवमानाः कपयः तमेव द्रुमम् आगताः यत्र प्रसुप्तः सः प्रवासी। वृक्षात् अकारान्तः पुल्लिङ्गः वृक्षशब्दः पंचमी विभक्तिः एकवचनं। वृक्षम् अकारान्तः पुल्लिङ्गः वृक्षशब्दः द्वितीया विभक्तिः एकवचनं। प्लवमानाः अकारान्तः पुल्लिङ्गः प्लवमानशब्दः प्रथमा विभक्तिः बहुवचनं। कपयः इकारान्तः पुल्लिङ्गः कपिशब्दः प्रथमा विभक्तिः बहुवचनं। तं सर्वनाम पुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनम्। एव अव्ययः द्रुमम् अकारान्तः पुल्लिङ्गः द्रुमशब्दः द्वितीया विभक्तिः एकवचनम्। आगताः अकारान्तः पुल्लिङ्गः आगतशब्दः प्रथमा विभक्तिः बहुवचनं। यत्र अव्ययः प्रसुप्तः अकारान्तः पुल्लिङ्गः प्रसुप्तशब्दः प्रथमा विभक्तिः एकवचनं। सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं। प्रवासी नकारान्तः पुल्लिङ्गः प्रवासिन् शब्दः प्रथमा विभक्तिः एकवचनं। प्लवमानाः विशेषणं कपयः विशेष्यः। तं विशेषणं द्रुमं विशेष्यः। आगताः प्रसुप्तः सः विशेषणानि प्रवासी विशेष्यः। वृक्ष से वृक्ष पर कूदते हुए बंदर उसी पेड़ पर आए जहां वह यात्री सोया। तं भूमौ शयानं निश्चलं च वीक्ष्य केचिदुद्धताः वानराः तस्य समीपं वृक्षादवातरन्। तं सर्वनाम पुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनं। भूमौ इकारान्तः स्त्रीलिङ्गः भूमिशब्दः सप्तमी विभक्तिः एकवचनं। शयानम् अकारान्तः पुल्लिङ्गः शयानशब्दः द्वितीया विभक्तिः एकवचनं। निश्चलम् अकारान्तः पुल्लिङ्गः निश्चलशब्दः द्वितीया विभक्तिः एकवचनं। च अव्ययः वीक्ष्य अव्ययः। केचित् अव्ययः उद्धताः अकारान्तः पुल्लिङ्गः उद्धतशब्दः प्रथमा विभक्तिः बहुवचनं। वानराः अकारान्तः पुल्लिङ्गः वानरशब्दः प्रथमा विभक्तिः बहुवचनं। तस्य सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं। समीपम् अकारान्तः नपुंसकलिङ्ग समीपशब्दः द्वितीया विभक्तिः एकवचनं। वृक्षात् अकारान्तः पुल्लिङ्गः वृक्षशब्दः पंचमी विभक्तिः एकवचनं। अवातरन् अवपूर्वक त्रिप्लवनसन्तरणयोः धातुः लङ्लकार प्रथमपुरुषः बहुवचनं।
उद्धताः विशेषणम वानराः विशेष्यः। उसको भूमि पर सोते हुए और निश्चल देखकर कुछ उद्दंड बंदर उसके समीप वृक्ष से उतरे। शनैः शनैः उपसृत्य तैः आक्रान्तः स भारः। शनैः अव्ययः, उपसृत्य अव्ययः, तैः सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः बहुवचनम्, आक्रान्तः अकारान्तः पुल्लिंगः आक्रान्त शब्दः प्रथमा विभक्तिः एकवचनं, सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं, भारः अकारान्तः पुल्लिंगः भारशब्दः प्रथमा विभक्तिः एकवचनम्। आक्रान्तः सः विशेषणे, भारः विशेष्यः। धीरे धीरे पास आकर उनके द्वारा वह भार आक्रमित किया गया। तदा यूथपतिरेकं शिरस्कं तस्माद् आहरत् स्वमस्तके च अधारयत्। तदा अव्ययः यूथपतिः इकारान्तः पुल्लिंगः यूथपति शब्दः प्रथमा विभक्तिः एकवचनम्, एकं सर्वनाम नपुंसकलिंग एक शब्दः द्वितीया विभक्तिः एकवचनं, शिरस्कम् अकारान्तः नपुंसकलिंग शिरस्क शब्दः द्वितीया विभक्तिः एकवचनं, तस्मात् सर्वनाम पुल्लिंग तत्शब्दः पंचमी विभक्तिः एकवचनम्, उदाहरत् उत्पूर्वक ह्री हरणे धातु लंग लकार प्रथम पुरुषः एकवचनं, स्वमस्तके अकारान्तः नपुंसकलिंग स्वमस्तक शब्दः सप्तमी विभक्तिः एकवचनं, च अव्ययः अधारयत् ध्रीय धारणे धातुः लंग लकार प्रथम पुरुषः एकवचनम्। एकं विशेषणं शिरस्कं विशेष्यः। स्वस्य मस्तकं स्वमस्तकं तस्मिन् स्वमस्तके। यूथस्य पतिः यूथपतिः। तब झुंड का स्वामी एक टोपी को उससे निकाला और अपने मस्तक पर धारण किया। ततः तदेव अनुकृतं सत्वरम अन्यैः कपिभिः। ततः अव्ययः तत् सर्वनाम नपुंसकलिंग तत् शब्दः प्रथमा विभक्तिः एकवचनम्, एव अव्ययः अनुकृतम् अकारान्तः नपुंसकलिंग अनुकृत शब्दः प्रथमा विभक्तिः एकवचनं, सत्वरम अव्ययः सत्वरम अकारान्तः नपुंसकलिंग सत्वर शब्दः प्रथमा विभक्तिः एकवचनम्, अन्यैः सर्वनाम पुल्लिंग अन्यत् शब्दः तृतीया विभक्तिः बहुवचनं, कपिभिः इकारान्तः पुल्लिंगः कपि शब्दः तृतीया विभक्तिः बहुवचनम्। उसके बाद शीघ्र ही दूसरे बंदरों के द्वारा वही अनुकरण किया गया। सोल्लासं चीत्कारं कुर्वन्तः ते कपयः तस्मिन् वृक्षे शाखायाः शाखाम् उदप्लवन्त। सोल्लासम अव्ययः, चीत्कारम अकारान्तः पुल्लिंगः चीत्कार शब्दः द्वितीया विभक्तिः एकवचनं, कुर्वन्तः तकारान्तः पुल्लिंगः कुर्वत् शब्दः प्रथमा विभक्तिः बहुवचनं, ते सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः बहुवचनं, कपयः इकारान्तः पुल्लिंगः कपि शब्दः प्रथमा विभक्तिः बहुवचनं, तस्मिन् सर्वनाम पुल्लिंग तत् शब्दः सप्तमी विभक्तिः एकवचनं, वृक्षे अकारान्तः पुल्लिंगः वृक्ष शब्दः सप्तमी विभक्तिः एकवचनं, शाखायाः आकारान्तः स्त्रीलिंगः शाखा शब्दः षष्ठी विभक्तिः एकवचनं, शाखाम् आकारान्तः स्त्रीलिंगः शाखा शब्दः द्वितीया विभक्तिः एकवचनं, उदप्लवन्त उत्पूर्वक प्लुङ्गतौ धातुः लङ्लकार प्रथमपुरुषः बहुवचनम्। उल्लासेन सह सोल्लासम्, ते विशेषणं कपयः विशेष्यः, तस्मिन् विशेषणं वृक्षे विशेष्यः। वे बंदर उल्लास के साथ चीत्कार करते हुए उस वृक्ष पर शाखा से शाखा पर कूदे। तेन कोलाहलेन प्रबोधितः सः पान्थः यावदुपरि वीक्षते तावत् कपीनां मस्तकेषु शिरोवेष्टनानि अपश्यत्। तेन सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः एकवचनं, कोलाहलेन अकारान्तः पुल्लिंगः कोलाहल शब्दः
तृतीया विभक्तिः एकवचनं प्रबोधितः अकारान्तः पुल्लिङ्गः प्रबोधितशब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनामपुल्लिङ्गः तत्शब्दः प्रथमा विभक्तिः एकवचनं पान्थः अकारान्तः पुल्लिङ्गः पान्थशब्दः प्रथमा विभक्तिः एकवचनं यावत् अव्ययः उपरि अव्ययः वीक्षते वि उपसर्गपूर्वक ईक्षदर्शने धातुः लट् लकार प्रथमपुरुषः एकवचनं तावत् अव्ययः कपीनाम् इकारान्तः पुल्लिङ्गः कपिशब्दः षष्ठी विभक्तिः बहुवचनं मस्तकेषु अकारान्तः नपुंसकलिङ्गः मस्तकशब्दः सप्तमी विभक्तिः बहुवचनं शिरोवेष्टनानि अकारान्तः नपुंसकलिङ्गः शिरोवेष्टनशब्दः द्वितीया विभक्तिः बहुवचनं अपश्यत् दृशिर्प्रेक्षणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं तेन विशेषणं कोलाहलेन विशेष्यः प्रबोधितः सः विशेषणे पान्थः विशेष्यः उस कोलाहल से जागा हुआ वह पथिक जैसे ही ऊपर देखता है वैसे ही बंदरों के मस्तकों पर टोपियों को देखा। रक्तवर्णानि तानि शिरोवेष्टनानि आसन रक्तवर्णानि अकारान्तः नपुंसकलिङ्ग रक्तवर्णशब्दः प्रथमा विभक्तिः बहुवचनं तानि सर्वनाम नपुंसकलिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनं शिरोवेष्टनानि अकारान्तः नपुंसकलिङ्ग शिरोवेष्टनशब्दः प्रथमा विभक्तिः बहुवचनं आसन् असभुवि धातुः लङ्लकार प्रथमपुरुषः बहुवचनं रक्तवर्णानि तानि विशेषणे शिरोवेष्टनानि विशेष्यः। वे टोपियाँ लाल रंग की थीं। तैश्चित्रितः अभवत् सः तरुः तैः सर्वनाम पुल्लिंग सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः बहुवचनं चित्रितः अकारान्तः पुल्लिंगः चित्रितशब्दः प्रथमा विभक्तिः एकवचनम् अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं तरुः उकारान्तः पुल्लिंगः तरुशब्दः प्रथमा विभक्तिः एकवचनम् उनसे वह वृक्ष रंग बिरंगा हुआ। तेन रमणीयेन तरोः स्वरूपेण भृशं हर्षितः सः पथिकः यावत् स्वभारम् अवलोकयति तावत् विषादं प्राप्तः। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनं रमणीयेन अकारान्तः नपुंसकलिंग रमणीय शब्दः तृतीया विभक्तिः एकवचनं तरोः उकारान्तः पुल्लिंगः तरुशब्दः षष्ठी विभक्तिः एकवचनं स्वरूपेण अकारान्तः नपुंसकलिंग स्वरूपशब्दः तृतीया विभक्तिः एकवचनं भृशम् अकारान्तः नपुंसकलिंग भृशशब्दः प्रथमा विभक्तिः एकवचनं हर्षितः अकारान्तः पुल्लिंगः हर्षितशब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं पथिकः अकारान्तः पुल्लिंगः पथिकशब्दः प्रथमा विभक्तिः एकवचनं यावत् अव्ययः स्वभारम् अकारान्तः पुल्लिंगः स्वभारशब्दः द्वितीया विभक्तिः एकवचनं अवलोकयति अवपूर्वक लोक्रि दर्शने धातुः लट् लकार प्रथमपुरुषः एकवचनं तावत् अव्ययः विषादम् अकारान्तः पुल्लिंगः वृषादशब्दः द्वितीया विभक्तिः एकवचनं प्राप्तः अकारान्तः पुल्लिंगः प्राप्तशब्दः प्रथमा विभक्तिः एकवचनं तेन रमणीयेन विशेषणे स्वरूपेण विशेष्यः हर्षितः सः विशेषणे पथिकः विशेष्यः। स्वस्य भारः स्वभारः तं स्वभारम वृक्ष के उस सुंदर स्वरूप से बहुत प्रसन्न हुआ वह पथिक जैसे ही अपने भार को देखता है वैसे ही विषाद को प्राप्त होता है। महती द्रव्य हानिर्मे जाता महती ईकारान्तः स्त्रीलिंगः महती शब्दः प्रथमा विभक्तिः एकवचनं द्रव्य हानि इकारान्तः स्त्रीलिंगः द्रव्य हानि शब्दः प्रथमा विभक्तिः एकवचनं मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं जाता आकारान्तः स्त्रीलिंगः जाता शब्दः प्रथमा विभक्तिः एकवचनं महती विशेषणं द्रव्यहानिः विशेष्यः जाता विशेषणं मेरी बहुत बड़ी द्रव्यहानि हुई। अधुना किं करोमि अधुना अव्ययः किं सर्वनाम नपुंसकलिंग किं शब्दः प्रथमा विभक्तिः एकवचनं करोमि डुक्रिय करणे धातुः लट् लकार उत्तम पुरुषः एकवचनं अब क्या करता हूँ क्व गच्छामि क्व अव्ययः गच्छामि
गमलरि गतौ धातुः लट्लकार उत्तमपुरुषः एकवचनं। कहाँ जाता हूँ? कथं दण्डयामि एतान् नृशंसान् मर्कटान्, कथम् अव्ययः दण्डयामि दण्डनिपातने धातुः लट्लकार उत्तमपुरुषः एकवचनं। एतान् सर्वनाम पुल्लिंग एतत् शब्दः द्वितीया विभक्तिः बहुवचनं। नृशंसान् अकारान्तः पुल्लिङ्गः नृशंस शब्दः द्वितीया विभक्तिः बहुवचनं। मर्कटान् अकारान्तः पुल्लिङ्गः मर्कट शब्दः द्वितीया विभक्तिः बहुवचनम्। एतान् नृशंसान् विशेषणे मर्कटान् विशेष्यः। नृन् शंसतीति नृशंसः, तान् नृशंसान्। इन नटखट बंदरों को कैसे दंडित करता हूँ? इति आक्रोशन स्वशिरस्कं हस्तेन उद्धृत्य प्राक्षिपत् सह भूमौ। इति अव्ययः आक्रोशन तकारान्तः पुल्लिङ्गः आक्रोशत् शब्दः प्रथमा विभक्तिः एकवचनं। स्वशिरस्कम् अकारान्तः नपुंसकलिङ्गः स्वशिरस्क शब्दः द्वितीया विभक्तिः एकवचनं। हस्तेन अकारान्तः पुल्लिङ्गः हस्तशब्दः तृतीया विभक्तिः एकवचनम्। उद्धृत्य अव्ययः प्राक्षिपत् प्रपूर्वक क्षिप प्रेरणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं। सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। भूमौ इकारान्तः स्त्रीलिङ्गः भूमि शब्दः सप्तमी विभक्तिः एकवचनं। वह ऐसा चिल्लाता हुआ अपनी टोपी को हाथ से निकालकर भूमि पर फेंका। तस्य चेष्टितं दृष्ट्वा वृक्षस्थाः कपयः अपि तमन्वकुर्वन्। तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं। तस्य सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं। चेष्टितम् अकारान्तः नपुंसकलिङ्ग चेष्टित शब्दः द्वितीया विभक्तिः एकवचनं। दृष्ट्वा अव्ययः वृक्षस्थाः अकारान्तः पुल्लिङ्गः वृक्षस्थ शब्दः प्रथमा विभक्तिः बहुवचनं। कपयः इकारान्तः पुल्लिङ्गः कपि शब्दः प्रथमा विभक्तिः बहुवचनम्। अपि अव्ययः तं सर्वनाम पुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनम्। अन्वकुर्वन् अनुपूर्वक डुक्रिय करणे धातुः लङ्लकार प्रथमपुरुषः बहुवचनम्। तत् विशेषणं चेष्टितं विशेष्यः। वृक्षस्थाः विशेषणं कपयः विशेष्यः। उसके उस चेष्टा को देखकर वृक्ष पर स्थित बंदर भी उसका अनुकरण किए। ततः सहसा तरोः पतितानि तानि शिरोवेशनानि आलोक्य पुनरपि हर्षितः सः पथिकः व्यचिनोत्। ततः अव्ययः सहसा अव्ययः तरोः उकारान्तः पुल्लिङ्गः तरुशब्दः पंचमी विभक्तिः एकवचनं। पतितानि अकारान्तः नपुंसकलिङ्ग पतित शब्दः द्वितीया विभक्तिः बहुवचनं। तानि सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः बहुवचनं। शिरोवेष्टनानि अकारान्तः नपुंसकलिङ्ग शिरोवेष्टन शब्दः द्वितीया विभक्तिः बहुवचनं। आलोक्य अव्ययः पुनः अव्ययः अपि अव्ययः। हर्षितः अकारान्तः पुल्लिङ्गः हर्षित शब्दः प्रथमा विभक्तिः एकवचनं। सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। पथिकः अकारान्तः पुल्लिङ्गः पथिक शब्दः प्रथमा विभक्तिः एकवचनं। व्यचिनोत् विपूर्वक ची चैने धातुः लङ्लकार प्रथमपुरुषः एकवचनं। पतितानि तानि विशेषणे शिरोवेशनानि विशेष्यः। हर्षितः सः विशेषणे पथिकः विशेष्यः। अकस्मात पेड़ से गिरे हुए उन टोपियों को देखकर फिर भी प्रसन्न हुआ वह पथिक उनको चुना। सत्वरम तम भारम शिरसा वहन प्रस्थितः स्वमार्गेण। सत्वरम अकारान्तः नपुंसकलिङ्ग सत्वर शब्दः प्रथमा विभक्तिः एकवचनं। तम सर्वनाम पुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं। भारम अकारान्तः पुल्लिङ्गः भार शब्दः द्वितीया विभक्तिः एकवचनं। शिरसा सकारान्तः नपुंसकलिङ्ग शिरस् शब्दः तृतीया विभक्तिः एकवचनं। वहन तकारान्तः पुल्लिङ्गः वहत् शब्दः प्रथमा विभक्तिः एकवचनं। प्रस्थितः अकारान्तः पुल्लिङ्गः प्रस्थित शब्दः प्रथमा विभक्तिः एकवचनं। स्वमार्गेण अकारान्तः पुल्लिङ्गः स्वमार्ग शब्दः तृतीया विभक्तिः एकवचनं। तं विशेषणं भारं विशेष्यः। स्वस्य मार्गः स्वमार्गः तेन स्वमार्गेण। शीघ्र ही उस भार को सिर से ढोता हुआ अपने मार्ग से प्रस्थान किया। उक्तम ही अचिंतितानि दुःखानि यथैवायान्ति देहिनां सुखान्यपि तथा मन्ये
दैवमत्रातिरिच्यते। अचिन्तितानि अकारान्तः नपुंसकलिङ्ग अचिन्त्यतशब्दः प्रथमा विभक्तिः बहुवचनं। दुःखानि अकारान्तः नपुंसकलिङ्ग दुःखशब्दः प्रथमा विभक्तिः बहुवचनं। यथा अव्ययः एव अव्ययः आयान्ति आङ् पूर्वक या प्रापणे धातुः लट् लकार प्रथमपुरुषः बहुवचनं। देहिनां नकारान्तः पुल्लिङ्गः देहिन् शब्दः षष्ठी विभक्तिः बहुवचनं। सुखानि अकारान्तः नपुंसकलिङ्ग सुखशब्दः प्रथमा विभक्तिः बहुवचनं। अपि अव्ययः तथा अव्ययः मन्ये मनज्ञाने धातुः लट् लकार उत्तमपुरुषः एकवचनं। दैवम् अकारान्तः नपुंसकलिङ्ग दैवशब्दः प्रथमा विभक्तिः एकवचनम्। अतिरिच्यते अतिपूर्वक ऋचिर्विरेचने धातुः लट् लकार प्रथमपुरुषः एकवचनम्। अचिन्तितानि विशेषणं दुःखानि विशेष्यः। प्राणियों के नहीं विचारे गए दुख जिस प्रकार से आते हैं वैसे ही सुख भी आते हैं। यहाँ भाग्य ही मुख्य कारण है। प्राप्तव्यमर्थं लभते मनुष्यो देवोऽपि तं लङ्घयितुं न शक्तः तस्मान्न शोचामि न विस्मयो मे यदस्मदीयं न हि तत्परेषाम्। प्राप्तव्यम् अकारान्तः पुल्लिङ्गः प्राप्तव्य शब्दः द्वितीया विभक्तिः एकवचनम्। अर्थम् अकारान्तः पुल्लिङ्गः अर्थशब्दः द्वितीया विभक्तिः एकवचनं। लभते दुलभश् प्राप्तो धातुः लट् लकार प्रथमपुरुषः एकवचनं। मनुष्यः अकारान्तः पुल्लिङ्गः मनुष्यशब्दः प्रथमा विभक्तिः एकवचनं। देवः अकारान्तः पुल्लिङ्गः देवशब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः तं सर्वनाम पुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनं। लङ्घयितुम् अव्ययः न अव्ययः। शक्तः अकारान्तः पुल्लिङ्गः शक्तशब्दः प्रथमा विभक्तिः एकवचनं। तस्मात् सर्वनाम नपुंसकलिङ्ग तत्शब्दः पंचमी विभक्तिः एकवचनं। न अव्ययः शोचामि शुच शोके धातुः लट् लकार उत्तमपुरुषः एकवचनं। न अव्ययः विस्मयः अकारान्तः पुल्लिङ्गः विस्मयशब्दः प्रथमा विभक्तिः एकवचनं। मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं। यत् सर्वनाम नपुंसकलिङ्ग यत् शब्दः प्रथमा विभक्तिः एकवचनं। अस्मदीयम् अकारान्तः नपुंसकलिङ्ग अस्मदीय शब्दः प्रथमा विभक्तिः एकवचनं। न अव्ययः हि अव्ययः तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। परेषाम् अकारान्तः पुल्लिङ्गः परशब्दः षष्ठी विभक्तिः बहुवचनं। प्राप्तव्यं विशेषणम् अर्थं विशेष्यः। मनुष्य प्राप्त करने योग्य धन को प्राप्त करता है, उसको लांघने के लिए देव भी समर्थ नहीं, इसलिए मैं शोक नहीं करता हूँ और न ही मुझे संदेह है। जो हमारा होता है वह दूसरों का नहीं होता है। इति 35 पाठः।